श्रीकूष्माण्डास्तोत्रम्। सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामर्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्वनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्धदुर्गां त्रिनेत्रां कमण्डलु चापबाणपद्म सुधाकलशचक्रगदा जपवटीधरां पट्टाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। हसरे मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरे नेत्रथ हसरोश्च ललाटकम् कौमारे पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतामाद्ये कूष्माण्डा नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च कूष्माण्डा नमोऽस्तु ते। त्वमाराध्यमहेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कूष्माण्डा नमोऽस्तु ते। दुर्वृत्तवृत्तसंहन्त्रे पापपुण्यफलप्रदे लोकानां तापसंहन्त्रे कूष्माण्डा नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्थित्यन्तकारिणी करालवदने काली कूष्माण्डा नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कूष्माण्डा नमोऽस्तु ते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्रे कूष्माण्डा नमोऽस्तु ते। शुद्धिज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशी कूष्माण्डा नमोऽस्तु ते। सुरासम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामर्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्वनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्धदुर्गां त्रिनेत्रां कमण्डलु चापबाणपद्म सुधाकलशचक्रगदा जपवटीधरां पट्टाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। हसरे मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरे नेत्रथ हसरोश्चललाटकम् कौमारे पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतामाद्ये कूष्माण्डा नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च कूष्माण्डा नमोऽस्तु ते। त्वमाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कूष्माण्डा नमोऽस्तु ते। दुर्वृत्तवृत्तसंहन्त्रे पापपुण्यफलप्रदे लोकानां तापसंहन्त्रे कूष्माण्डा नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली कूष्माण्डा नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कूष्माण्डा नमोऽस्तु ते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्रे कूष्माण्डा नमोऽस्तु ते। शुद्धिज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशी कूष्माण्डा नमोऽस्तु ते। सुरासम्पूर्णकलशं रुधिरालुप्तमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामर्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्वनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्धदुर्गां त्रिनेत्रां कमण्डलु चापबाणपद्म सुधाकलशचक्रगदा जपवटीधरां पट्टाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। हसरे मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरे नेत्रथ हसरोश्चललाटकम् कौमारे पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतामाद्ये कूष्माण्डा नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च कूष्माण्डा नमोऽस्तु ते। त्वमाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कूष्माण्डा नमोऽस्तु ते। दुर्वृत्तवृत्तसंहन्त्रे पापपुण्यफलप्रदे लोकानां तापसंहन्त्रे कूष्माण्डा नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्थित्यन्तकारिणी करालवदने काली कूष्माण्डा नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कूष्माण्डा नमोऽस्तु ते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्रे कूष्माण्डा नमोऽस्तु ते। शुद्धिज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशी कूष्माण्डा नमोऽस्तु ते। सुरा सम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामर्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्वनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्धदुर्गां त्रिनेत्रां कमण्डलु चापबाणपद्म सुधाकलशचक्रगदा जपवटीधरां पट्टाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। हसरे मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरे नेत्रथ हसरोश्चललाटकम् कौमारे पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतामाद्ये कूष्माण्डा नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्दे कूष्माण्डा नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च कूष्माण्डा नमोऽस्तु ते। त्वमाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कूष्माण्डा नमोऽस्तु ते। दुर्वृत्तवृत्तसंहन्त्रे पापपुण्यफलप्रदे लोकानां तापसंहन्त्रे कूष्माण्डा नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली कूष्माण्डा नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कूष्माण्डा नमोऽस्तु ते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्रे कूष्माण्डा नमोऽस्तु ते। शुद्धज्ञानमये पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशी कूष्माण्डा नमोऽस्तु ते। सुरा सम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु। मा कूष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामर्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्वनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्धदुर्गां त्रिनेत्रां कमण्डलु चापबाणपद्म सुधाकलशचक्रगदा जपवटीधरां पट्टाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। हसरे मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरे नेत्रथ हसरोष्यललाटकम् कौमारे पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतामाद्ये कूष्माण्डा नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च कूष्माण्डा नमोऽस्तु ते। त्वमाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कूष्माण्डा नमोऽस्तु ते। दुर्वृत्तवृत्तसंहन्त्रे पापपुण्यफलप्रदे लोकानां तापसंहन्त्रे कूष्माण्डा नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्थित्यन्तकारिणी करालवदने काली कूष्माण्डा नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कूष्माण्डा नमोऽस्तु ते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्रे कूष्माण्डा नमोऽस्तु ते। शुद्धज्ञानमये पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशी कूष्माण्डा नमोऽस्तु ते। सुरा सम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामर्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्वनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्धदुर्गां त्रिनेत्रां कमण्डलु चापबाणपद्म सुधाकलशचक्रगदा जपवटीधरां पट्टाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगदकर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। हसरे मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरे नेत्रथ हसरोशललाटकं कौमारे पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतामाद्ये कूष्माण्डा नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्दे कूष्माण्डा नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च कूष्माण्डा नमोऽस्तु ते। त्वमाराध्यमहेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कूष्माण्डा नमोऽस्तु ते। दुर्वृत्तवृत्तसंहन्त्रे पापपुण्यफलप्रदे लोकानां तापसंहन्त्रे कूष्माण्डा नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली कूष्माण्डा नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कूष्माण्डा नमोऽस्तु ते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्रे कूष्माण्डा नमोऽस्तु ते। शुद्धिज्ञानमये पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशी कूष्माण्डा नमोऽस्तु ते। सुरा सम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामर्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्वनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्धदुर्गां त्रिनेत्रां कमण्डलु चापबाणपद्म सुधाकलशचक्रगदा जपवटीधरां पट्टाम्बरपरिधानां कमनीयां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। हसरे मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरे नेत्रथ हसरोष्यललाटकं कौमारे पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतामाद्ये कूष्माण्डा नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्दे कूष्माण्डा नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च कूष्माण्डा नमोऽस्तु ते। त्वमाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कूष्माण्डा नमोऽस्तु ते। दुर्वृत्तवृत्तसंहन्त्रे पापपुण्यफलप्रदे लोकानां तापसंहन्त्रे कूष्माण्डा नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली कूष्माण्डा नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कूष्माण्डा नमोऽस्तु ते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्रे कूष्माण्डा नमोऽस्तु ते। शुद्धिज्ञानमये पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशी कूष्माण्डा नमोऽस्तु ते। सुरा सम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामर्थं चन्द्रार्धकृतशेखरां। सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्वनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्धदुर्गां त्रिनेत्रां कमण्डलु चापबाणपद्म सुधाकलशचक्रगदा जपवटीधरां पट्टाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। हसरे मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरे नेत्रथ हसरोष्यललाटकम् कौमारे पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतामाद्ये कूष्माण्डा नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्दे कूष्माण्डा नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च कूष्माण्डा नमोऽस्तु ते। त्वमाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कूष्माण्डा नमोऽस्तु ते। दुर्वृत्तवृत्तसंहन्त्रे पापपुण्यफलप्रदे लोकानां तापसंहन्त्रे कूष्माण्डा नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली कूष्माण्डा नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कूष्माण्डा नमोऽस्तु ते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्रे कूष्माण्डा नमोऽस्तु ते। शुद्धिज्ञानमये पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशी कूष्माण्डा नमोऽस्तु ते। सुरा सम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामर्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां। कूष्माण्डां च यशस्वनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्धदुर्गां त्रिनेत्रां कमण्डलु चापबाणपद्म सुधाकलशचक्रगदा जपवटीधरां पट्टाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। हसरे मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरे नेत्रथ हसरोष्यललाटकं कौमारे पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतामाद्ये कूष्माण्डा नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्दे कूष्माण्डा नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च कूष्माण्डा नमोऽस्तु ते। त्वमाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कूष्माण्डा नमोऽस्तु ते। दुर्वृत्तवृत्तसंहन्त्रे पापपुण्यफलप्रदे लोकानां तापसंहन्त्रे कूष्माण्डा नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली कूष्माण्डा नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कूष्माण्डा नमोऽस्तु ते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्रे कूष्माण्डा नमोऽस्तु ते। शुद्धिज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशी कूष्माण्डा नमोऽस्तु ते। सुरा सम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामर्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्वनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्धदुर्गां त्रिनेत्रां कमण्डलु चापबाणपद्म सुधाकलशचक्रगदा जपवटीधरां पट्टाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। हसरे मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरे नेत्रथ हसरोशललाटकम् कौमारे पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतामाद्ये कूष्माण्डा नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्दे कूष्माण्डा नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च कूष्माण्डा नमोऽस्तु ते। त्वमाराध्यमहेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कूष्माण्डा नमोऽस्तु ते। दुर्वृत्तवृत्तसंहन्त्रे पापपुण्यफलप्रदे लोकानां तापसंहन्त्रे कूष्माण्डा नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली कूष्माण्डा नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कूष्माण्डा नमोऽस्तु ते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्रे कूष्माण्डा नमोऽस्तु ते। शुद्धिज्ञानमये पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशी कूष्माण्डा नमोऽस्तु ते। सुरा सम्पूर्णकलशं रुधिरालुप्तमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कूष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामर्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्वनीं भास्वरां भानुनिभामनाहतस्थितां चतुर्धदुर्गां त्रिनेत्रां कमण्डलु चापबाणपद्म सुधाकलशचक्रगदा जपवटीधरां पट्टाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। हसरे मे शिरः पातु कूष्माण्डा भवनाशिनी हसलकरे नेत्रथ हसरोश्चललाटकम् कौमारे पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम दिगदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतामाद्ये कूष्माण्डा नमोऽस्तु ते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये कूष्माण्डा नमोऽस्तु ते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च कूष्माण्डा नमोऽस्तु ते। त्वमाराध्यमहेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि कूष्माण्डा नमोऽस्तु ते। दुर्वृत्तवृत्तसंहन्त्रे पापपुण्यफलप्रदे लोकानां तापसंहन्त्रे कूष्माण्डा नमोऽस्तु ते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली कूष्माण्डा नमोऽस्तु ते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे कूष्माण्डा नमोऽस्तु ते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्रे कूष्माण्डा नमोऽस्तु ते। शुद्धिज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशी कूष्माण्डा नमोऽस्तु ते।